पुष्णं देवानमृतविसरैः इन्दुमाश्राव्यसम्यक् भाभिस्वाभिरसयति रसं यः परं नित्यमेव। क्षीणं क्षीणं पुनरपि च तं पूरयत्येवमीदृक् दोलालिल्लोलसितहृदयं नौमि चिद्भानुमेकम्। शब्दार्थत्वविवर्तमानपरमज्योतिरुचो भूपतेः उद्गीतोऽब्जिदितः पुरोर्णतया यस्यत्रयी मण्डलम्। भास्वद्वर्णपदक्रमेरिततमः सप्तस्वरास्वैर्वियत् विद्यास्यन्दनमुन्नयन्यवनमस्तस्मै परब्रह्मणे। ओमित्यन्तर्नदते नियतं यः प्रतिप्राणिशब्दो वाणी यस्मात् प्रसरति परा शब्दतन्मात्रगर्भा। प्राणापानौ वहति च समौ यो मिथो ग्राससक्तौ देहस्थं तं सपदि परमादित्यमाद्यं प्रपद्ये। यस्त्वच्चक्षुः श्रवणरसनाघ्राणपाण्यङ्घ्रिपाणी पायूपस्थस्थितिरपि मनो बुद्ध्यहङ्कारमूर्तिः। तिष्ठत्यन्तर्बहिरपि जगद्भासयन् द्वादशात्मा मार्तण्डं तं सकलकर्णाधारमेकं प्रपद्ये। यासामित्रावरुणसदनादुच्छरन्ती त्रिषष्टिं वर्णानत्र प्रकटकरणैः प्राणसङ्गात् प्रसूतान् तां पश्यन्तीं प्रथममुदितां मध्यमां बुद्धिसंस्थां वाचं वक्त्रे करणविशदां वैखरीं च प्रपद्ये। पुष्णं देवानमृतविसरैः इन्दुमाश्राव्यसम्यक् भाभिस्वाभिरसयति रसं यः परं नित्यमेव। क्षीणं क्षीणं पुनरपि च तं पूरयत्येवमीदृक् दोलालिल्लोलसितहृदयं नौमि चिद्भानुमेकम्। शब्दार्थत्वविवर्तमानपरमज्योतिरुचो भूपतेः उद्गीतोऽब्जिदितः पुरोर्णतया यस्यत्रयी मण्डलम्। भास्वद्वर्णपदक्रमेरिततमः सप्तस्वरास्वैर्वियत् विद्यास्यन्दनमुन्नयन्यवनमस्तस्मै परब्रह्मणे। ओमित्यन्तर्नदते नियतं यः प्रतिप्राणिशब्दो वाणी यस्मात् प्रसरति परा शब्दतन्मात्रगर्भा। प्राणापानौ वहति च समौ यो मिथो ग्राससक्तौ देहस्थं तं सपदि परमादित्यमाद्यं प्रपद्ये। यस्त्वच्चक्षुः श्रवणरसनाघ्राणपाण्यङ्घ्रिपाणी पायूपस्थस्थितिरपि मनो बुद्ध्यहङ्कारमूर्तिः। तिष्ठत्यन्तर्बहिरपि जगद्भासयन् द्वादशात्मा मार्तण्डं तं सकलकर्णाधारमेकं प्रपद्ये। यासामित्रावरुणसदनादुच्छरन्ती त्रिषष्टिं वर्णानत्र प्रकटकरणैः प्राणसङ्गात् प्रसूतान् तां पश्यन्तीं प्रथममुदितां मध्यमां बुद्धिसंस्थां वाचं वक्त्रे करणविशदां वैखरीं च प्रपद्ये।